नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्तिञ्जनाय श्रीमते पथीनां पतये नमो नमो धमाय च नमः आचरे जायराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च कन्यां शिवदां शिवां वियदीकारसंयुक्तं बीजहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्मा यतयः शुद्धचेतसः जायन्ति परमानन्दमाया ज्ञानाम्बुराशयः वाङ्मया ब्रह्मसूत्रस्मात् षष्ठं वक्रसमन्वितं सूर्यो वामश्रोत्रबिन्दुसंयुक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद ततो गन्धरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः तैषाष्टौ वसवः तैषैकादशरुद्राः तैषाष्टमादशादित्याः तैषा विश्वे देवास्तोमपास्या तैषा या दुधाना असरा रक्षा भद्रं कर्णे विष्णुयाम देवाः सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्मयत्रा स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवनि धन्यतायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूजा विश्ववेदाः धमाय च नमः आचरे जायराय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च कन्यां शिवदां शिवां वियदीकारसंयुक्तं बीजहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्मा यतयः शुद्धचेतसः जायन्ति परमानन्दमाया ज्ञानाम्बुराशयः वाङ्मया ब्रह्मसूत्रस्मात् षष्ठं एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद ततो गन्धरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः तैषाष्टौ वसवः तैषैकादशरुद्राः तैषाष्टमादशादित्याः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय